हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 31तमं दिनम्। द्वितीय अध्यायस्य द्विचत्वारिंशत्तमः श्लोकः। यामिमां पुष्पितां वाचं प्रवदन्त्यविपश्यतः वेदवादरथा पार्थ नान्यदस्तीति वादिनः। अत्र पदच्छेदः याम् इमां पुष्पितां वाचं प्रवदन्ति अविपश्चितः वेदवादरताः पार्थ न अन्यद् अस्ति इति वादिनः। पुनः अग्रिमं श्लोकमपि युगपत् पठामः। कामात्मानस्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति। पदच्छेदः कामात्मानः स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति। अत्र पदार्थम् एकवारं पश्यामः। अत्र याम् इमाम् अनन्तरं पुष्पिताम् इत्युक्ते पुष्पसहिताम् इत्युक्ते पुष्पसहितः वृक्षः तादृशवृक्षवत् इति पुष्पिताम्। एतद् वाक् इत्यस्य विशेषणम्, अत्र वाचम् इत्यस्य विशेषणं पुष्पिताम् इति द्वितीया एकवचने। प्रवदन्ति वदन्ति इति अर्थः। पुनः अविपश्चितः, अत्र अविपश्चितः इत्यत्र अज्ञानिनः अथवा अल्पज्ञानिनः इति तत्र अर्थः। पुनः वेदवादरताः इत्युक्ते वेदस्य वादः इत्युक्ते वेदस्य वाक्यम् अत्र बहुवचने अपि स्वीकर्तुं शक्नुमः। वेदस्य वाक्यानि, वेदानां वाक्यानि वेदवादाः, वेदवादेषु रताः इति वेदवादरताः। पुनः तत्रापि तत्पुरुषः पार्थ अर्जुनः। पुनः न अन्यत् अस्ति इति वादिनः। ये वदन्ति ते वादिनः, वादः येषाम् अस्ति इति वादिनः। पुनः अग्रिमश्लोके कामात्मानः, अत्र कामः एव आत्मा, येषां ते इति कामात्मानः इत्युक्ते कामपराः, इत्युक्ते कामः एव प्रधानम् इति अर्थः। येषां ते इति कामात्मानः। पुनः स्वर्गपराः, अत्र स्वर्गः एव परः इति। पुनः स्वर्गपराः इत्युक्ते स्वर्गः एव मुख्यः विषयः तेषाम् इति स्वर्गपराः। पुनः जन्मकर्मफलप्रदाम्, अत्र द्विधा विग्रहः दृश्यते, परन्तु अत्र कथमुच्यते चेत् कर्मणः फलं कर्मफलं, जन्म एव कर्मफलम् इति जन्मकर्मफलं, जन्मकर्मफलं प्रददाति इति जन्मकर्मफलप्रदा इति स्त्रीलिङ्गे। आम्, किमर्थं स्त्रीलिङ्गे? वाक् इत्यस्य विशेषणम्, अतः स्त्रीलिङ्गे तस्य वाच्यम् इति द्वितीया विभक्ति पूर्वतनश्लोके, अतः अत्र जन्मकर्मफलप्रदाम् इति द्वितीया विभक्तौ अस्ति। पुनः क्रियाविशेषबहुलाम्, ओके अत्रैव अस्ति, क्रियाविशेषबहुलां, क्रियाणां विशेषाः क्रियाविशेषाः ते बहुलाः, यस्यां वाचि तां वाचम् इति स्वर्ग इति तां वाचम् इति क्रियाविशेषबहुलाम् इति अर्थः। पुनः भोगैश्वर्य गतिं प्रति, अत्र भोगश्च ऐश्वर्यं च भोगैश्वर्ययोः गतिः इति भोगैश्वर्यगतिः तदेकं। पुनः अन्यत्र भोगः एव ऐश्वर्यम् इत्यपि विग्रहः दृश्यते क्वचित्। तथैव अत्रापि जन्मकर्मफलप्रदाम् इत्यत्रापि जन्म च कर्मफलं च इत्यपि तत्र द्वन्द्वसमासः अपि क्रियते, परन्तु अत्र कथं क्रियते? जन्म एव कर्मफलम् इति स्वीक्रियते. So these are two variations you can see for these two shabdas. अस्तु, अर्थः अवगतः इति मन्ये। इदानीम् एकवारं
अन्वयम् एकवारं पश्यामः. अत्र सम्पूर्ण अन्वयः मया दत्तः. So even it includes the second shloka also. हे पार्थ प्रवदन्ति. अत्र अविपश्चितः प्रवदन्ति. So अज्ञानिनः वदन्ति. अज्ञानिनः किम् अथवा कीदृशाः अज्ञानिनः इति चेत् कामात्मानः अविपश्चितः, स्वर्गपराः अविपश्चितः, वेदवादरताः अविपश्चितः प्रवदन्ति. सो ते किम् इति वदन्ति? नान्यदस्ति इति, न अन्यदस्ति इति ते वदन्ति, प्रवदन्ति, प्रकर्षेण वदन्ति. किमर्थम् एतद् वदन्ति? एतां वाचं किमर्थं वदन्ति इति पृच्छामः चेत् न अन्यदस्ति इति एतां वाचं कीदृशी वाक् वर्तते? जन्म कर्म फलप्रदा वाक्, भोग क्रियाविशेष बहुला वाक् इयमस्ति. तां वाचम् इमे अविपश्चितः वदन्ति. सो किमर्थं वदन्ति? ते अविपश्चितः तां वाचं किम् उद्दिश्य वदन्ति इति पृच्छामः चेत् भोगैश्वर्य गतिं प्रति ते तां वाचं प्रवदन्ति इति अर्थः. So this is Anvaya is simpler. So let us try to understand the each word. अस्तु, अत्र अविपश्चितः इति स्वीकुर्मः. अत्र अविपश्चितः वदन्ति. के अविपश्चितः इति चेत् ये शास्त्रं सम्पूर्णं न जानन्ति, इत्युक्ते अल्पज्ञाः अथवा अज्ञाः. शास्त्रम् अल्पं जानन्ति अथवा शास्त्रमेव न जानन्ति इति तेषां इति अर्थः. ते एव तत्र अविपश्चितः इति उच्यते. अविपश्चित् इति शब्दः अविपश्चितः इति बहुवचने. के भवन्ति अविपश्चितः इति चेत् अत्र प्रसङ्गे कर्मकाण्डस्य आचरणं ये कुर्वन्ति ते, इत्युक्ते कर्मकाण्डस्य एव आचरणं ये कुर्वन्ति ते. अत्र तेषां मतौ अत्र ज्ञानकाण्डम् इत्येतत् वेदे एव नास्ति इति तेषाम् अभिप्रायः वस्तुतः. ते किं वदन्ति? अत्र वेदः इति वदामः चेत् कर्मकाण्डमेव वेदः, तस्मात् अन्यत् किमपि नास्ति, अत्र ज्ञानकाण्डं नास्ति इति तेषाम् अभिप्रायः. अतः अत्र प्रसङ्गे ते सम्पूर्णं न जानन्ति इति कारणेन अत्र अविपश्चितः इति अत्र उच्यते. अविपश्चितः इति चेत् कर्मकाण्डिनः, इत्युक्ते कर्म एव प्रधानम् इति मन्यमानाः. अतः ते अविपश्चितः इति भवति. अस्तु, अविपश्चितः ते कीदृशाः सन्ति? अत्र त्रीणि विशेषणानि सन्ति. अत्र एते कामात्मानः सन्ति, स्वर्गपराः सन्ति, वेदवादरताः सन्ति. प्रथमं ते वेदवादरताः सन्ति. अत्र वेदेषु यानि वाक्यानि सन्ति तेषु वाक्येषु एव रताः सन्ति, अत्र वाक्यार्थेषु एव रताः सन्ति. अत्र वेदः इत्यत्र कर्मकाण्डम् इत्येव उच्यते. कर्मकाण्डवाक्येषु ते रताः सन्ति, इत्युक्ते कर्मकाण्डे यदेदुक्तं तस्य आचरणमेव ते कुर्वन्ति इति तत्र अर्थः. अत्र कर्मकाण्डे किम् अस्ति? अत्र लौकिकफलं किमपि भवति, तत् फलप्राप्त्यर्थम् एतत् कर्म करणीयं, पुनः एतत् फलप्राप्त्यर्थं तत् कर्म करणीयम्, एवं तत्र भवति. इट्स् जस्ट् कैटलाग् आफ् फलमन्त कर्म. इदानीं वृष्टिप्राप्त्यर्थं किं करणीयं, धनप्राप्त्यर्थं किं करणीयं, धान्यप्राप्त्यर्थं किं करणीयं, पुत्रप्राप्त्यर्थं किं करणीयम्, एवं तत्र लौकिकसुखं किम् अस्ति, अत्र कीदृश लौकिकसुखार्थं तत्र किं करणीयम् इति तत्र भवति. अतः तेषु एव ते रताः भवन्ति. So they are very much involved in that कर्मकाण्डम् itself. अतः एव एतद् सकाम धर्मानुष्ठानम् उच्यते. सकाम नाम अत्र कामः इत्यत्र लौकिकः कामः इत्येव अस्माभिः अवगन्तव्यम्. अत्र धनधान्यपुत्रप्राप्तिः इत्येव एतत् सर्वं तत्र लौकिक धन
लौकिककामः इत्येव भवति ते तस्य कामस्य निवारणमेव ते इच्छन्ति अतः एव ते कर्मकाण्डस्य अनुसरणं कुर्वन्ति कर्म कुर्वन्ति अतः तेषां विश्वासः महान् वर्तते अत्र वेदवाक्येषु कर्मकाण्डवेदवाक्येषु इति वेदवादरताः इति पुनः ते कीदृशाः सन्ति कामात्मानः अत्र लौकिककामात्मानाः सन्ति अत्र तेषां प्रधानलक्ष्यं तु लौकिककामः एव तन्निमित्तमेव ते कर्म कुर्वन्ति इति तत्र कामात्मानः पुनः कीदृशाः सन्ति स्वर्गपराः अपि च सन्ति स्वर्गपराः इत्युक्ते अत्र कर्मकाण्डे श्रेष्ठं स्थानम् अथवा श्रेष्ठं लक्ष्यं किं तत्र इति पृच्छामः चेत् तत्र स्वर्गप्राप्तिः इत्येव तत्र लक्ष्यं भवति so that is the ultimate aim for the karmakandis the swargapraptihi tatha so basically it's a better loka and better body so that is the aim for the karmakanda so swargaparaha ityukte swargah eva tesha mukhyam lakshyam bhavati tadrishaah swargaparaah अतः अविपश्चितः कीदृश अविपश्चिताः सन्ति एते कामात्मानाः सन्ति कामपराः सन्ति स्वर्गपराः सन्ति वेदवादरताः सन्ति ते किं वदन्ति न अन्यदस्ति इति वदन्ति इत्युक्ते एतस्मात् अन्यत् किमपि नास्ति अत्र कर्मकाण्डे यदुक्तं तद् शास्त्रद्वारा यद्वयं कृत्वा वयं कुर्मः तदेव श्रेष्ठं तस्मात् परं किमपि नास्ति अत्र अल्टिमेट थिंग इज द स्वर्ग इज द अल्टिमेट थिंग दैट्स व्हाट दे टॉक अत्र पुनः एतत् न अन्यदस्ति इति वाचं ते प्रवदन्ति पुनः एषा वाक् कीदृशी अस्ति सो दट् टु हाउ विल दे से पुष्पितां वाचं प्रवदन्ति so they tell in more attractive way so pushpitam imam vacham te pravadanti but why do they say that how do they make interesting because so bhogaishwarya gatim prati kriya vishesha bahulam imam pushpitam vacham pravadanti so there is nothing nananna anyadasti iti भोगैश्वर्य गतिं प्रति क्रिया विशेष बहुलाम इमाम पुष्पितां वाचं प्रवदन्ति अत्र क्रिया विशेष बहुलाम नाम there will be multiple kriya for them so for this one you have to do this for this you have to do that for this you have to do this so there are multiple kriyas multiple karma karyani tatra bhavanti homa yajnadi karmani tatra bahuni bhavanti so kriya vishesha bahula means the multiple kriya will be there so that kind of watch they say and bhogaishwarya gatim prati tat kimartham kriyate bhogartham aishwaryartham cha tat kriyate atra bhogartham cha aishwaryartham cha karyani karaniyani iti tasmat anyat kimapi nasti iti imam pushpitam vacham te avipashitah vadanti iti atra अर्थः अत्र भोगः नाम अत्र सुखम् इति अर्थः ऐश्वर्यं नाम ईश्वरभावः अत्र ईश्वरः नाम लॉर्डशिप पवर द वेल्थ एंड पवर so bhogah is wealth and aishwaryam is power so for attaining bhoga and aishwarya there are multiple kriyas out there so they tell these are the best one there is nothing beyond it and that's what they say so now so janma karma phala pradam so this is the something related to our shastra but our shastra says what it says is sa vak कीदृशी अस्ति जन्म कर्म फलप्रदा अस्ति एषा वाक् सो जन्म एव कर्म फलं तत् यदि तत् कर्म वयं कुर्मः तस्मात् पुण्यं वा पापं वा भवति तस्मात् पुनः जन्म प्राप्तव्यमेव अतः तत् कर्म जन्म ददाति अतः जन्म कर्म फलं प्रददाति तादृशीं वाचं ते
avipaschitah vadanti iti tatra tatparyam. Avagamyate iti manye. So it's if you are able to understand each word, that's easier to get the meaning. So here mainly it is trying to criticize the karma kandis. That means those who follow only the karma kanda and those who claim that karma kanda is the ultimate. So for them, this is the ninda vachanam for them. Okay, so vedavadarataha kamatmanaha swargaparaha tasmat nananyadisti iti vadinaha avipaschitaha janma karma phalapradam kriya vishesha bahulam imam pushpitam vacham bhogaishwarya gatim prati pravadanti iti atra अन्वयः. इदानीं शाङ्करभाष्यं याम् इमां वक्ष्यमाणां पुष्पितः इव वृक्षः शोभमानाम् इत्युक्ते श्रूयमान रमणीयां वाचं वाक्यलक्षणां प्रवदन्ति. के अविपश्चितः इत्युक्ते अमेधसः येषां बुद्धिः न महती वर्तते इति अमेधसः अविवेकिनः इति अर्थः. अविपश्चितः नाम अमेधसः अविवेकिनः इत्यर्थः. वेदवादरताः बह्वर्थवाद फलसाधनप्रकाशकेषु वेदवाक्येषु रताः इति वेदवादरताः. अत्र बह्वर्थवादफलसाधनप्रकाशकेषु the vakyams which tell the फलसाधनं. So फलसाधनप्रकाशकं वाक्यं. So तादृशेषु वेदवाक्येषु ये रताः, they only depend on the Vedawakyas which tell them what to do to attain what. So तादृशेषु वाक्येषु रताः वेदवादरताः. हे पार्थ न अन्यत् इत्युक्ते अन्यत् किं स्वर्ग पश्वादि फलसाधनेभ्यः कर्मभ्यः अन्यत् न अन्यत् अस्ति इति. इत्युक्ते अत्र स्वर्गः स्वर्गप्राप्तिः पशुप्राप्तिः इत्यादि फलसाधनेभ्यः कर्मभ्यः अन्यत् किमपि नास्ति इति तेषां वादः इति. एवं वादिनः इत्युक्ते वदनशीलाः एते अविपश्चितः इति तत्र उच्यते. अस्तु. Okay, we'll also read this second shlokas व्याख्यानम् also. अत्र कामात्मानः कामस्वभावाः कामपराः कामः एव मुख्यं तेषाम् इति. पुनः स्वर्गपराः अत्र स्वर्गः परः पुरुषार्थः येषां ते स्वर्गपराः स्वर्गप्रधानाः. पुनः जन्मकर्म फलप्रदाम् इत्युक्ते कर्मणः कर्मफलं जन्मैव जन्मकर्मफलं तत् प्रददाति इति जन्मकर्मफलप्रदाताम् इति जन्मकर्मफलप्रदां वाचं पुनः प्रवदन्ति इति अनुषज्यते. सो तां वाचं प्रवदन्ति इति अत्र योजनीयम् इति उच्यते. पुनः क्रियाविशेषबहुलां क्रियाणां विशेषाः. सो अनेकाः क्रियाः अत्र क्रियाविशेषाः ते बहुलाः यस्यां वाचि तां क्रियाविशेषबहुलाम् इति उच्यते. इत्युक्ते स्वर्ग पशुपुत्राद्यर्थाः क्रियाविशेषाः. So what kind of kriyas they talk about? स्वर्गप्राप्त्यर्थं पशुप्राप्त्यर्थं पुत्रप्राप्त्यर्थं धनप्राप्त्यर्थं धान्यप्राप्ति. You can add everything, all the laukika कामार्थम् इति. So स्वर्गपशुपुत्राद्यर्थाः यया वाचा बाहुल्येन प्रकाश्यन्ते. And भोगैश्वर्य गतिं प्रति भोगस्य ऐश्वर्यं च भोगैश्वर्ये तयोर्गतिः इत्युक्ते तयोः प्राप्तिः इति भोगैश्वर्यगतिः. तां प्रति साधनभूताः ये क्रियाविशेषाः तद्बहुलां तां वाचं प्रवदन्तः मूढाः. अत्र मूढाः इति एषः साक्षात् वदति. मूढाः संसारे परिवर्तन्ते इति अभिप्रायः. So they keep doing the same thing and they keep revolving in the same samsara. That is all for today. Thank you all for watching this video online. If you have any questions or suggestions, please post them on the comment section below.
And if you like this video, please like and share this video with others. धन्यवादः. वयं पुनः मिलिष्यामः.